श्रीराहुस्तोत्रम् नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं नमस्ते सर्वभक्षाय घोररूपाय वै नमः त्वं ब्रह्मवर्णो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रेत संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मे भवन्ति क्षणमात्रकं धूम्रवर्णो भवान् राहुरक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमैकादशे चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदं पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णं रौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राह मोक्षकरं नृणाम् अस्य स्तोत्रस्य महात्मा राहुपीडा विनश्यति रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः सराहु प्रियतां मम।